फलश्रुतिः। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भुतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने फलश्रुतिः। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भुतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने फलश्रुतिः। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भुतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने फलश्रुतिः। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भुतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने फलश्रुतिः। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य
स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्।
मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्त्रजं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। नमो कर्पुत्राय शनैश्चराय निहारवर्णजनमेचकाय। श्रुत्वा रहस्यं भवकामदश्च फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु ते प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय ताराराय शुद्धबुद्धिप्रदायिने। फलश्रुतिः य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। इति श्री भविष्यपुराणे श्री शनि नमस्तुतिः सम्पूर्णा।